हरे नमः गुरुवैरप्पा चरणं नारायणाखिल गुरो भगवन् नमस्ते सर्वत्र गोविन्दनाम सङ्कीर्तनं गोविन्दा गोविन्दा दशकं 5 विराट् पुरुष उत्पत्ति व्यक्ताव्यक्तमिदं न किञ्चिदभवत् प्राक्प्राकृतप्रक्षये मायायां गुणसाम्यरुद्धविगृधौ द्वय्या गदायां लयं नो मृत्युश्च तदामृतं च समभून् नाप्नो न रात्रेः स्थितिः तत्रैकस्त्वमशिष्यताः किल परानन्तप्रकाशात्मना कालकर्मगुणाश जीवनिवगा विश्वं च कार्यं विभो सिल्लीलारधिमेयुषी त्वयि दधा निर्लीनतामाययुः देशां नैव वदन्त्यसत्त्वमयि भोः शक्त्यात्मना दृष्टतां नो चेत् किं गगनप्रसूनसदृशां भूयो भवे सम्भवः एवं च द्विपरार्थकालविगता वीक्षांसि सृक्षात्मिका बिभ्राणे त्वयि सुक्षुभे त्रिभुवनि भावाय माया स्वयं मायादः खलु कालशक्तिरखिला दृष्टं स्वभावोऽपि च प्रादुर्भूय गुणान् विकास्य विदधु तस्या सहायक्रियाम् माया सन्निहितो अभ्रविष्टवपुषा साक्षीति गीतो भवान् वेदैस्तां प्रतिबिम्बतो विविशिवान् जीवोऽपि नैवापरः कालादिप्रतिबोधिदात भवता संजोदिदा च स्वयं माया सा खलु बुद्धितत्त्वमसृजत् योऽसौ महानुच्यते तत्रासौ त्रिगुणात्मकोऽपि च महान् सत्त्वप्रधानः स्वयं जीवेऽस्मिन् खलु निर्विकल्पमगमिद्युद्बोध निष्पादकः चक्रेऽस्मिन् सविकल्पबोधगमगत् तत्त्वं महान् कल्वसौ सम्भुष्टं त्रिगुणैस्तमोधिबहुलं विष्णो भवेत्प्रेरणा सम्भुष्टं त्रिगुणैस्तमोधिबहुलं विष्णो भवत्प्रेरणा सोऽहं च त्रिगुणक्रमात् त्रिविधताम् आसाद्य वैगारिको भूयस्तैजसतामसा विधिभवन् आद्येन सत्त्वात्मना देवान्यन्त्रियमानिनो कृतदिशा वादार्कपार्श्वश्विनो वह्निन्द्राच्युतमित्रकान् विदुविधि श्रीरुद्रशारीरकान् बुद्ध्यहङ्कृतिमिलत् चित्ताख्यवृद्ध्यन्वितं गच्छान्तःकरणं विबोधवबलात् सत्त्वांश एवासृज जातस्तैजसदोदशेन्द्रियगणस्तत्तामसांशात् पुनः तन्मात्रं नपसो मरुत्पुरपते शब्दो जनित्वद्बलात् शब्दाद्व्योमतदक्षस जितविभो स्पर्शं दधो मारुतं तस्माद्रूपमतो मगोद शरसं दोयं च कन्दं मही एवं माधवपूर्वपूर्वकलनात् आद्याद्यधर्मान्वितं बोधक्राममिमं त्वमेव भगवन्
प्राकाशयस्तामसा ये दे भूतगणास्तदेन्द्रियगणा देवाश्च जाताकृत नोषे कुर्भुवनाण्डनिर्मितविदौ देवैरमीपिस्तदा त्वं नानाविधशुक्तिभिर्नुतगुणः तत्त्वान्यमुञ्जाविषं श्रेष्ठाशक्तिमुदीर्यता निकडयन् हैरण्यमण्डं व्यदाः अण्डं तत्खलु पूर्वसृष्टसलिलेत् अधिष्ठत्सहस्रं समाः निर्भिन्दन्न कृदाश्च दुर्दश जगत् रूपं विराडाह्वयम् साहस्रैः करपादमूर्तनिवहैर्निःशेषजीवात्मको निर्बाधोऽसि मरुत्पुराधिपसमां त्रायस्व सर्वामयात् हरे नमः गुरुवैरपाचलं नारायणागिरगुरो भगवन्नमस्ते सर्वत्र गोविन्दनामसङ्कीर्तनं गोविन्दा गोविन्दा।